मुक्तसङ्गो नहं वादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। मुक्तसङ्गः अनहंवादी धृति उत्साह समन्वितः सिद्धि असिद्ध्योः निर्विकारः कर्ता सात्विकः उच्यते। मुक्तसङ्गो नहंवादी मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। कर्ता सात्विक उच्यते। मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते।